നമസ്കാരം എല്ലാവർക്കും എൻ്റെ പുതിയ വീഡിയോയിലേക്ക് സ്വാഗതം ഭദ്രകാളി പത്ത് കണ്ടേ കാളി മഹാകാളി കാളനീരണി കാളകണ്ടാത്മജാതീ ശ്രീ ഭദ്രകാളി നമോസ്തുദേ दीनरक्षणदक्षे श्री भद्रकाली नमोस्तुदे चराचरजगन्नादे चन्द्रसूर्याग्निलोचने चामुण्डे चण्डमुण्डे श्री भद्रकाली नमोस्तुदे महैश्वर्यप्रदे महात्रिभुरसुन्दरी हावीरे श्री भद्रकाली नमोस्तुदे सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि सर्वमन्त्रस्वरूपे श्री भद्रकाली नमोऽस्तु दे, दे। प्रदे देवी पुण्य पुण्य पुण्यपुण्यफलप्रदे परब्रह्मस्वरूपे श्री भद्रकाली नमोस्तुदे भद्रमूर्ति भगाराध्ये भक्तसौभाग्यदायिके भवसङ्गनाशे श्री भद्रकाली नमोस्तुदे निस्तूले निष्कले नित्ये निरबायि निरामये नित्यशुद्धे निर्मले श्रीभद्रकाली नमोऽस्तुदे पञ्चमी पञ्चभूदेशी पञ्चसङ्ख्योपचारिणि पञ्चशिल्पीढरूपे श्रीभद्रकाली नमोऽस्तुदे कन्मषारिण्यववाग्ने चिन्मये सन्मये शिवे पद्मनाभे अभिवन्दे श्रीभद्रकाली नमोऽस्तुदे भद्रकाली पत्तु भक्ते भद्रालये जबल् जवं ओधवोर्कुं स्रविपोर्कुं प्राप्तमां सर्वमङ्गळं श्रीभद्रकाली नमः श्रीभद्रकाली नमः श्रीभद्रकाले नमः